वाल्मीकीय रामायणं बालकाण्डं अथ चतुर्विंशः सर्गः। ततः प्रभाते विमले कृतान्ही कमरिन्दमौ विश्वामित्रं पुरस्कृत्य नद्यास्तीरमुपागतौ। ते च सर्वे महात्मानो मुनयः संस्कृतव्रतः उपस्थाप्य शुभाम्नावं विश्वामित्रमथाब्रुवन्। आरोहतु भवान्नावं राजपुत्रस्पुरस्कृतः अरिष्ट गच्छ पन्थानं मा भूत्कालस्य पर्ययः। विश्वामित्रस्तथेयुक्ता तान्ऋषिन् प्रतिपूज्य च ततार सहितास्ताभ्यां सरितं साङ्गरङ्गमां। तत्र शुश्राव वैशब्दं तोयसंरभवर्धितं राध्यमागम्य तोयस्य तस्य शब्दस्य निश्चयं। ज्ञातु कामो महातेजः सह रामः कनीयशा अथ रामः सरिन्मध्ये प्रपच्छ मुनिपुङ्गवं। वारिणो विद्यमानस्य किमयं तु मुलोधनिः राघवस्य वचः श्रुत्वा कौतूहलसमन्वितं। कथयामास धर्मात्मा तस्य शब्दस्य निश्चयं कैलासपर्वते राम मनसा निर्मितं परं। ब्रह्मणानरसार्दूल तेनेदं मानसंसरः तस्मात् शुश्रावसरसः शायोध्यामुपगूहते। शरः प्रवृत्ता शरयुः पुण्या ब्रह्मसरश्च्युता तस्यायमतुलः शब्दो जाह्नवीमभिवर्तते। वारि संक्षोभजो राम प्रणामं नियतः कुरु। ताभ्यां तु ताबुभौ कृत्वा प्रणामामतिधार्मिकौ तीरं दक्षिणमासाद्य जग्मतुर्लघुविक्रमौ। शवनं घोरसङ्कासं दृष्ट्वा नरवरात्मजः अभिप्रहतमेक्ष्वाकः प्रपच्छ मुनिपुङ्गवम्। अहो वनमिदं दुर्गं झिल्लिकागणसंयुतं भैरवैः श्वापदैर्कीर्णं शकुन्तैर्दारुणारवैः नानाप्रकारैः शकुनैर्वाश्यद्भिर्भैरवश्वनैः सिंहव्याघ्रवराहैश्च वारणैश्चापि शोभितं। धवाश्वकर्णककुभैर् विल्वतिण्डूकपाटलैः सङ्कीर्णं वदरीभिश्च किं निन्दं दारुणं वनं। तमुवाच महातेजा विश्वामित्रो महामुनिः श्रूयतां वत्स काकुत्स्थ यस्येतद्दारुणं वनम्। एतौ जनपदौ स्फीतौ पूर्वमास्तां नरोत्तम मलदाश्च करुषाश्च देवनिर्माणनिर्मितौ। पुरावृत्तवधे राम मलेन समभिप्लुतम् क्षुधा चैव सहस्राक्षं ब्रह्महत्या समाविशत्। तमिन्द्रं मलिनं देवा ऋषयश्च तपोधनः कलशैः स्नापयामासुर्मलं चास्य प्रमोचयन्। इह भूम्यां मलं दत्त्वा देवः कारुषमेव च शरीरजं महेन्द्रस्य ततो हर्षं प्रपेदिरे। निर्मलो निष्कुरुषश्च शुद्धं इन्द्रो यथाभवत् ततो देशस्य सुप्रीतो वरं प्रादादनुत्तमम्। इमौ जनपदौ स्फीतौ ख्यातिं लोके गमिष्यतः मलदाश्च करुष्वाश्च ममाङ्गलमलधारिणौ। साधु स्वाधीति तं देवः पाकशासनमब्रुवन् देशस्य पूजां तां दृष्ट्वा कृतां शक्रेण धीमता। एतौ जनपदौ स्फीतौ दीर्घकालमरिन्दम मलदाश्च करुष्वाश्च मुदिता धनधान्यतः। कस्यचित्त्वाथ कालस्य यक्षिणी कामरूपिणी वलं नागसहस्रस्य धारयन्ति तदा झभुत्। ताटकानाम भद्रं ते भार्या सुन्दस्य धीमतः मारिचो राक्षसः पुत्रो यस्यः शक्रपराक्रमः। वृत्तबाहुर्महाशीर्षो विपुलास्य ततुर्महान् राक्षसो भैरवाकारो नित्यं त्रासयते प्रजः। इमौ जनपदौ नित्यं विनाशयति राघव मलदांश्च कुरुषाश्च ताटका दुष्टचारिणी। सेयं पन्थानमावृत्य वसत्यत्यर्भयोजने अतः एव च गन्तव्यं ताटकाया वनं यतः। श्वबाहुवलमाश्रित्य जहिमां दुष्टचारिणीं मन्नियोगादिमं देशं कुरु निष्कण्टकं पुनः। न हि कश्चिदिमं देशं सक्तो ह्यागन्तुमीदृशं यक्षिण्या घोरया राम उत्सादितमसह्यया। एतत्ते सर्वमाख्यातं यथैतद्दारुणं वनं यक्षाचोत्सादितं सर्वमद्यापि न निवर्तते।
इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदि काव्ये बालकांडे चतुर्विंशः सर्गः।